ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಾಖ್ಯಾಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ವಿದ್ಯತೆ. ಆವಾಹನಂ ನ ಜಾನಾಮಿ ವಿಸರ್ಜನಂ ಪೂಜಾಂಚೈವ ನ ಜಾನಾಮಿ ತವ ದಾಸೋಸ್ಮಿ ಸರ್ವದಾ. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಃ ಏವಂ ಭವೇತ್. ಆವಾಹನಂ ನ ಜಾನಾಮಿ ವಿಸರ್ಜನಂ ಪೂಜಾಂ ಚ ಏವ ನ ಜಾನಾಮಿ ತವ ದಾಸಃ ಅಸ್ಮಿ ಸರ್ವದಾ. ಏತಸ್ಯ ಅನ್ವಯಃ ಏವಂ ಭವೇತ್. ಆವಾಹನಂ ನ ಜಾನಾಮಿ ವಿಸರ್ಜನಂ ನ ಜಾನಾಮಿ ಪೂಜಾಂಚ ನ ಜಾನಾಮಿ ಏವ ಸರ್ವದಾ ತವ ದಾಸಃ ಏವ ಅಸ್ಮಿ ಅಥವಾ ಸರ್ವದಾ ತವ ದಾಸಃ ಅಸ್ಮಿ. ಅತ್ರ ಅಯಂ ಸಾಮಾನ್ಯಃ ಅರ್ಥಃ ಭವತಿ. ಮಾನಸಿಕಿ ಪೂಜಾ, दैहिकी पूजा एवं वाचिकी पूजा चेति पूजात्रयं भवति. त्रैविध्यं भवति पूजाक्रमः. अत्र वयं भक्त्या प्रार्थनां कुर्मः, अर्चनां कुर्मः. यत्किमपि वयं कुर्मः सः भगवान् सम्प्रीतः भूत्वा स्वीकुर्यात् इति अस्माकं प्रार्थना विद्यते. अतः कश्चन भक्तः विनम्रो भूत्वा एवं प्रार्थयति, हे देव, हे भगवन्, अहं तव आवाहनं न जानामि. कथम् आवाहनं कृत्वा पूजां कुर्यात् इति अहं न जानामि. तव आवाहनम् अहं न जानामि, आवाहनस्य क्रमं न जानामि. एवमेव देवस्य विसर्जनं, यदा पूजार्थं वयं भक्त्या आवाहनं कृत्वा प्रतिमादिषु देवस्य शक्त्याः आवाहनं कृत्वा अनन्तरं वयं विसर्जनं कुर्मः पूजायाः अन्ते. तादृशं क्रमम् अहं न जानामि. यः क्रमः मया ज्ञातः सः साधुः क्रमः वा अथवा असाधुः क्रमः वा इति अहं न जानामि, न अवगच्छामि. मम ज्ञानं सम्यक् नास्ति. पुनश्च सपर्याम् अपि अहं न जानामि, पूजाम् अहं न जानामि, अर्चनाम् अहं सम्यक् न जानामि, अर्चनायाः क्रमम् अहं सम्यक् न जानामि. किन्तु अहं तव दासः अस्मि. अतः मम आवाहनक्रमेषु, विसर्जनक्रमेषु, पूजायाः येषु केषु क्रमेषु यत्र कुत्रापि दोषः भवति चेत् तं दोषं क्षमस्व. यतः अहं भवतः दासः अस्मि, भक्तः अस्मि. भक्त्या मया यत्किमपि कृतं तत्सर्वं स्वीकरोतु इति भावना अत्र प्रकटिता विद्यते. अयं श्लोकः अनुष्टुप् छन्दसि वर्तते. एकवारं गायाम. आवाहनं न जानामि विसर्जनं पूजाञ्चैव न जानामि तव दासोऽस्मि सर्वदा. पुनरपि एतादृशं श्लोकमेकं स्वीकृत्य आगमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.